शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तभक्तानाम् एकदन्तमुपास्महे। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। स्खलितपादानां भूमिदेवावलम्बं त्वया जाता पराधीनं त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्यः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतः स्वामाराध्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यं प्रभवति। तनीयां सम्पांसं तव चरणपङ्केरुहभवम् विरञ्चिसञ्चिन्मन्विरचयति लोकानविकलम्। वहत्येनं सौरिं कथमपि सहस्रेण शिरसाम् नरसंशुद्धेनं भजति पतितो दूढनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्तश्रुतिधरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां द्रष्टा मुररिपुवराहस्य भवति। वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरावीजनया। भयात्रातुं दातुं फलमपि च पाञ्चाशमधिकम् शरण्ये लोकानां तव हि चरणादेव निपुणौ। हरिस्वामाराध्य प्रणतजन सौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत्। सर्वो विद्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामत्यन्तं प्रभवति मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमन्दायोधनरथः। तदा केशः सर्वं हिमगिरिसुते कामविकृपाम् अभाङ्गत्ये लब्ध्वा जगति गमनङ्गो विजयते। प्रणकाञ्चीरामा करिकलवकुम्भस्तनगता परिश्रेणा मध्ये परिणतशरच्चन्द्रवदना ददर्पाणान्वासं श्रुतिमपि तथा नाकरतलैः। सुरस्तादास्तां नः पुरमधिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटविवाटी परिवृते। मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिचन निरानन्दलहरी। मणिमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदिमरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारा सारै चरणयुगलां तर्विगलितैः प्रपञ्चं सिञ्चन्ते पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभमध्युष्टं स्वमात्मानं कृत्वा स्वपिशुकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशद्वसुदलकलास्रत्रिवलय त्रिरेखाभिस्वाब्दं तव शरणकोणापरिणताः। त्वदीयं सौन्दर्यं तु हिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकोत्सुक्यादमरललना यान्ति मनसा तपो विदुष्प्रापामपि गिरिशसायुज्य परवीं। नरं वर्षीयांसं नयनविरसं धर्मसुजडं तवापाङ्गालोके पतितवसुधानद्विशतः। गलद्वेणीबन्ध कुचकलशविस्रस्तसिचयः कटात्कुट्यत्काञ्च विगलितदुगूला युवतया। शितो षट्पञ्चादशतमधिकपञ्चाशशतके पुरासेवा शशिशतपञ्चाशसनिधे दिवि षट्त्रिंशन्मनसि च चतुष्षष्टिरिदिये। मयूखास्तेषामप्युमरितव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाचूटमकुटां वरद्रासत्राणस्फटिकघटिकाकुशलकरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधत्ते। मधुक्षीरद्राक्षा मधुरिमधुरीणा पणितया
कवीन्द्राणां चेतः कमलवनपालातपरुचिं भजन्ते ये सन्तः कथचिदरुणामेव भवति विरिञ्चित्प्रेयस्तास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनमभि सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याज्ञाभिस्वां सा जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणैः श्रीसरणिभिः दिवं सर्वामुर्वी मरुणिमनिमग्नां स्मरति यः भवन्तस्यत्तस्यद्वनहरणिशालीननयना सहोर्वस्यावस्य कति कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य तददो हरार्धं ध्यायेभ्यो हरमहिषिते मन्मदकलां ससज्जः संक्षोभं नयति वनिता युज्यति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदिग्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिपयः ज्वरपृष्टां दृष्ट्वा सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामभ्युपरि कमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महान्तं पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवा स्तवाज्ञामालम्ब्य क्षणचलितयो भूलहितयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हि ते सस्वन्मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं भजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विदितिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमसना जाहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्याय स्तव भवति यन्मे विलसितं सुधामाप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपज्यन्ते विश्वे विदिशतमुखमुखाद्यादिविशतः करालं यक्षेणं कबलितवतः कालकलना नसम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटविविधः कठोरे कोटीरे सलसिजे जन्भारिमकुटं प्रणम्रेऽर्पेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोऽग्निर्विजयते स्वदेहो भूताभिर्घृणिभिरणिमाज्याभिरभितः निषेव्ये नित्ये त्वामहमति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्यातन्त्रे सकलमतिसन्धाय भुवनं स्थितस्तत्तसिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिः कामक्षितिरदशरविशीतकिरणः
स्मरोऽहं सशक्रस्तदन च परामारहरयः अमीरुल्लेखाभिस्तिस्रुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रिदैविलमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलया शिवाग्नो जुह्वन्तः सुरविकृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी त्वयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन विवृशे तवाज्ञाचक्रस्थं तपनशशिकोटिज्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः काञ्चायाञ्चा शशिकिरणसारूप्य सरणेः विधूता तद्भान्ता विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसजरम् यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमध्यत्वयैव तव स्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवत्तं जननि महती तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयादाया दृष्टिस्थिरमुपचारं रचयति कटिस्वन्तं शक्यातिमिरपरिपन्धिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धैर्धनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमीरतप्तं त्रिभुवनं तवाधारे मूले सह समयालास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविबुद्धिस्य दयया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदं यतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूर्णसकलं चन्द्रसकलं धनुसौलासीरं किमति न निबध्नाति दिशणाम् दुनोदुद्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमदनवाटी विरविणां तनोतु क्षेमं तव वदन सौन्दर्यलहरी करीवाहस्रोतरसरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरीभारतिमिर विषावल्लैर्बन्धीकृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्यादलिकलभसश्रीविरलकैः हरितं ते वक्त्रं परिहसति भङ्गेरुहरुचिरम् धरस्मेरे यस्मिन् दशररुचिजलरुचिरे सुगन्धो माद्यन्ति स्मरदहन चक्षुर्मधुरिः ललाटं लावण्यद्युतिविमलमाभाति तव द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रसकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिधः सुधालेपस्फूर्तिर्वर्णमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् घोरभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्सूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया
तृतीयाजे दृष्टिर्दरदलित हेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसविषयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं सत्कर्नाम हरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणं शिवे शृङ्गाराद्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहेभ्यो भीता सरसिंह सौभाग्यजननी सर्वेषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यन्नं गरुतैव पक्ष्माणि ददति पुराम्बे दुश्चित्तप्रशमनसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोत्तं सकलिके तवा कर्णा कृष्ण स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रस्तृतीयमिदमीशानदयिते पुनः स्रष्टुं देवां द्रुहिणहरिरुद्रानुपरतां रजस्त्वत्त्वं बिभ्रत्तमैति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रे नेत्रैररुणधरतस्यामरुचिभिः नरसोणा गङ्गा त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये तदुन्मेषाज्ञातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन वैशून्यचकिताः निरीयन्ते तोये नियतमनिमेषा सपरिकाः इयं च श्रीर्बद्धर्चदपुटकवाटं कुवलयं जहाति प्रज्यूषे निशच विघटय्य प्रविशति दृशाद्रागी यस्या दरदलितनीलोत्पलरुचा दवीयां सुन्दीनं समयकृपया मामभिशिवे अनेनायं धन्यो भवति न चैते हानिर्यता वने वा हर्मे वा समकरनिपातो विमकरः अराळं ते पाणियुगलमगराजन्यतनये न केशामाधत्ते कुसुमसरकोदण्डकुतुकम् तिरस्चीनो यत्र श्रवणपदमुल्लङ्घ्यविलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानदिशणां स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगळम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरथम् यमारुह्याद्रुह्यत्यवनिरधमर्केन्दुशरणम् महावीरो मारप्रमदपतये सज्जितवते सरस्वत्या सूक्ते अमृतलहरी कौसलहरी विभञ्जा सर्वाणि श्रवणचुलुकाभ्यामविरलम् अजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुचुडिमा अनस्ते सीतां सौरमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशिनिशि भृशं काञ्चिकदया अविश्रान्तं पञ्चगुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदक्षश्च विमये सरस्वत्या मूर्तिं परिणमति माणिक्यवपुषा रणे जिह्वा दैत्या नवलुटशिरस्त्रैकवचिभिः निर्वृत्तैः चण्डां सन्त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशतकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबला विपञ्चा गायन्ति विविधमपदानं पशुपते त्वया वन्दे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणे निचुलयति चोळेन निवृतं कराग्रेण सृष्टं तुहिनगिरिणा वत्सलतया
गिरीशेणोदस्तं मुहुरधरपाणालकृत्य करग्राह्यं शम्भोर्मुखमुकुरवृत्तं गिरिसुते कथंकारं रोमस्तव चुबुकमौपम्यरहितं भुजश्लेषान्नित्यं पुरदमयितुः कण्टकवली तव ग्रीवा दत्ते मुकलमलनालं श्रियमियं स्वतश्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका गळे रेखास्तिस्रो गतिगमकनीतैकनिपुणे विवाहव्यानन्दप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां सिद्धिनिगमसीमानयव ते मृणाले मृद्वीनां तव भुजलतानां चतुस्रूणां चतुर्भिः सौन्दर्यं सरसिजभवः सौतिवदनैः नखेर्यः सन्त्रस्यन् प्रथममदनादन्तिकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुज्योते नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथं मे कयाचिद्वा सौम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणं समं देवी स्कन्दद्विपदवदनवीतं स्तनयुगं तदेवं न खेदं हरति सततं प्रस्तुतमुखं कुलितहृदयो हासजनकः सकुम्भो हेरम्बं परिवृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमाणिक्यकुतुभौ रसन्देहः सन्दो नगपतिपताके मनसि नः पिबन्तौ तो यस्मादविदितवधूसङ्गरसिकौ कुमारावज्जापि द्विरदवदनक्रौञ्चदळनो वहत्यम्बस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्तामणिविरमलां हारलतिकां कुचाभोगबिम्बाधररुचिभिरन्तस्य वलितां प्रतापव्यामिश्रां पुरतमयितुं कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावार परिवहति सारस्वतमिव दयावच्चा दत्तं द्रविडशिशुरास्वाद्यत्कवयत् कवीनां प्रौढानाम् अजनिकमनीयकवयः हरक्रोधज्वालावलिभिरवलीलेन वपुषा गभीरे तेनाभिसरसीकृतसर्गो मनसि यः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्थां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरङ्गाकृतिश्रिभे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधिया विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनूभूतं व्योम प्रविशदिव नाभिं कुहरणीं शिरो गङ्गावर्तस्थनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः नचेलीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं शिर्षेर्गिरिशनयनानां विजयते निसर्गक्षीणश्च स्तनतटभरेण क्लवंसुः समन्मूर्ते नारी जलकसनकैस्तैव चिरं ते मध्यश्च त्रुटिततटिनीतीरतरुणा समावस्थास्लेमो भवतु कुशलं शैलतनये कुचो सज्जस्त्रिजत्तडगडिनकोर्वासविदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवळिलवली वल्लिविरिका गुरुत्तं विस्तारं क्षितिधरपति पार्वती निजानितं वाच्यजत्वयहरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बं प्राग्धारस्तगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपटली मुभाभ्यामोरुभ्यामभयमपि निर्जित्य भवति सुहृताभ्यां पद्यो प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निशङ्गौ जङ्घेते विषमविशुको बाढमकृता यदग्रे दृश्यन्ते दशसरफलापादयुगली
नखाग्रच्छद्मानस्वरमकुटसाणैकैशिका श्रुतीयामूर्धानां ददति तव यौ शैकरतया ममाप्येतौ मातस्य स्थितया देहि चरणौ ययो वाद्यं पादः पशुपतिजटाजूटतटिनी ययो लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयाच्यन्तं यदभिहननाय श्रूयते वसूनामीशानः प्रमदवनकं केलितरवे मृषा कृत्वा गोत्रस्थलनमधिवैलक्ष्यसमितं ललाटे भक्तारं चरणकमले ताडयति ते चिरादन्तस्सल्यं दहनकृतमुन्मीलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमृतिसृजन्तौ समयिनः सरोजं तत्पादौ जननि चेतश्चित्रमिह किं पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतस्सद्भिः कठिनकमले कर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरविद यदा दायान्यस्तं दृशति दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशिशुभिः तरूणां दिव्यानां हसत इव ते चण्डीचरणौ फलानि स्वस्तेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमानाय ददतौ ददाने दीनेभ्यः श्रियमनिशमासानुसदृशी ममन्दं सौन्दर्यं प्रकरमकरन्दं विकरति तवास्मिन् मन्दारस्तवकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणश्चरणतां पदन्यासक्रीडा परिचमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिका चलालाचक्षाणां चरणकमलं चारुचरिते गतस्ते मञ्चत्वं द्रुहिणहरिरुद्वेषरभृतः शिवस्वच्छाया गलितकपटप्रच्छदपटः त्वदीयानां भासं प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशां दोक्तिकुतुकम् हराळकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशतुबलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरसिजारोह विषये जगत्रातं शम्भो जयति करुणा काचिदरुणा कलङ्कं कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूय निबडयति नूनं तव कृते पुराराधेरन्तः पुरमसि ततस्वच्चरणयोः सपर्या मर्यादा तरलकर्णानामसुलभा तदा हेते नीता शतमुखमुखा सिद्धिमतुलम् तव द्वारोपान्तस्थितिभिरणिमाज्याभिरमराः फलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः होमा न भवति पतिकयमिहनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गकुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदु हरे पद्मे पद्मं हरसचरे मुद्रितनयां दुरीया कापि त्वं दुरधिगमनि सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कदय कलितालक्तकरसं पिबीयं विद्याते तव चरणनिर्देशनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्मा विधिहर सपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः करानन्दाभिख्यं रसयति रसं त्वद्भजनवान्
प्रदीपज्वालाभिर्दिवसनकरनीराजनविधिः सुधासूते चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधि सौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् इति श्री आदिशंकराचार्य कृत सौंदर्यलहरी निज तपःफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अशोक त्रिभुवन शिवाभ्यां हृदि पुनरवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियम् गलन्ति शम्भो त्वच्चरित सरितः किल्बिषरजो दलन्ति ढीकुय्या सरणिषु पतन्ति विजयताम् दिशन्ति संसार भ्रमण परितापोपशमनम् वसन्ति मच्छेतो हृदभुवि शिवानन्दलहरी त्रयी वेद्यं हृज्यं त्रिपुरहरमाज्यं त्रिनयनम् जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदाः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शम्भो तव सुमपदाम्भोज भजनम् ऋतौ शास्त्रे वेद्ये कविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथित कृपया पालय विभो घटो वा मृत्पिण्ड शृणुरपि च सुधूम्नोऽग्निरचलः वटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचः स्तोत्रफणितौ करश्चाभ्याख्यायं श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यदा बुद्धिः सुक्तौ रजतमिति काचास्मणिमणिः जलैपाश्चे क्षीरं भवति मृगतुष्टानुसलिलम् तदा देवभ्राञ्च भजति भवदन्यं जडजनो महादेवेशं त्वां मनसि च समत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्धं जडमतिः समद्वैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जनयः न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेद्धृदयमिह किं तेन वपुषा वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः क्वचिद्भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वा दृशिखरे जले वा वह्नो वा वसतु वसते किं पदफलम् सदा यस्मै वान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः को दीनस्तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुत्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः
तयैव क्षन्तव्या शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणी उपेक्षा नो चेत् किं न हरसि भवद्ध्यानविमुखां दुरासा भूयिष्ठां विधिलिपिमसक्तो यदि भवान् शिरस्तद्वैदात्रं नन खलु सुवृतं पशुपते कथं वा निर्नत्यं करनखमुखेनैव लुलितं विरिञ्चि दीर्घायुर्भवतु भवता तत्परशिरा चतुष्कं संरक्षं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया पाति शिवते कटाक्ष व्यापार स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मा सगरति सम्भ्रमजुषां निलिम्बानां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदासा च कियती कदा वा मद्राक्षां वहसि करुणापूरितदृशा दुरासा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत्यव शिवकृतार्था खलु वयम् सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाखास्फटितझटिति स्वैरमभितः कपालिन् भिक्षो मे हृदय कविमज्जन्त चपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधारं दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटितां स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विसदां जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो प्रलोभाद्यैरद्धाहरण परतन्त्रोधनि गृहे प्रवेशोद्युक्तः संभ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवादीनं कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विरित्वं विष्णुत्वं दिशसि खलु तस्या फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि पहान् पक्षिमृगता मद्दृष्ट्वा तद्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिर्मदकलमोक्षस्य ककुदी स्थितग्नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमुगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिश तव भवाङ्घ्रियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहान् समाश्लिष्टाग्राय स्फुटजलजगन्धान् परिमला नलाभ्यां ब्रह्माजैर्मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजामरसुरभिचिन्तामणिगणे शिरस्थे सीतांसौ चरणयुगलस्थे विलशुभे कमर्थं दास्येऽहं भवतु भवदद्धं मम मनः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यं शिवभक्ति दुर्यजनता सांगच्च संभाषणे सालोक्यं च चराचरात्मकतनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्
त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम् त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसौ सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्मपचने गर्भिर्मुखाध्यक्षता पात्रे काञ्चनगर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामी त्रिलोकी गुरु नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामद्यपलायनौषधमतिज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया ज्वालोग्रस्सकलामरातिभयदक्षेलः कथं वा त्वया दृष्टं किञ्च करे धृतकरतले किं पक्वजम्बूफलम् जिह्वायां निहितश्च सिद्धघटिका वा कण्ठदेशे भृतः हिन्दे नीलमणिर्विभूषणमयं शम्भो महात्मान् वद नालं वा सकृदेव देव भवतः सेवा नतिर्वानुतिः पूजा वा स्मरणं कदा श्रवणमप्यालोकनं मादृशम् स्वामिन्न स्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यै कथं लभ्यते पश्यद्देवगणं त्रसन्मुनिगणं नश्यत् प्रपञ्चं लयम् पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयप्रदो योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदवृता पूर्णे प्रसन्ने मनः कुम्भे साम्भतवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निजशरीरागारशुद्धिं वहाम् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां बुधिमादरेण सुमनः सङ्घाः समुज्जन्मनो मन्दानं दृढभक्तिरज्जुसहितं कृत्वा मदित्वा ततः सोमं कल्पतरं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिप्रसन्नः शिवः सोमः सद्गणसेवित मृगधर पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाधो निधिः प्राग्वल्भेन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलिता काला सुखा विस्तृता ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते लीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवश्च चरिताम्भोरासि दिव्यामृतैः हृत्केदारिकयाश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकर्णने जिह्वा चित्तशिरोङ्घ्रिहस्तनयन स्तोत्रैरहं प्रार्थितो
मामज्ञापय तन्निरूपय मुहुर्मामेव मामेव चः गाम्भीर्यं परिखापदं घनधृतिप्राकारभुजद्गुण स्तोमश्चाप्तबलं घनेन्द्रियचयो द्वाराणि देहे स्थितः वेदा वस्तु समृद्धिरिच्च किल सामग्रि सामेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छत्वमितस्ततं गिरिशभो मय्येव वासं कुरु स्वामिन्नादिगिरातमामकमनः कान्तार सीमान्तरे वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमुग्रकरीन्द्रभङ्गो घनशार्दूलविखण्डनोस्तजन्तुः गिरिशो विशदा कृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः दण्डस्य खशिखान्वितैर्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारैर्दीपिते चेतः पक्षिशिखामणे ध्वजवृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगली नीले विहारं कुरु आकीर्णे नखराजिकान्तिविभवैरुज्जः सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे शम्भुद्यानवसन्तसङ्गिनि हृदा रामे गजीर्णच्छदा स्रष्टा भक्तिलताच्छटा विलसिता पुण्यप्रवालाश्रिता दीप्यन्ते गुणगोरका जपवचर पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमिनि स्वाताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषरुद्वासनाविष्कृतम् शम्भुद्यानसरोवरं व्रजमनोहं सावतं सस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्बोजलमालोच्यता स्थैर्योपघ्नमुपेच भक्तिलतिका शाखोपशाखान्विता उच्चैर्मांसकायमानपटलीमाक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममनसकृत्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं सञ्जारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममनकृत्सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं भृङ्गीचानटनोत्कटः करिमलग्राही स्फुरन्माधव आह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्वर्षस्सु मनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः कारुण्यामृतवर्षिणे घनविपद्ग्रीष्मच्छिदा कर्मटम् विद्यासस्यफलोदयाय सुमनः संसेव्यमिच्छाकृतिम् लक्षग्रं मयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशेन शिखी समस्तफणिनां नेत्रा कलापीनताम् हि प्रणवोपदेशनिनदैकेकीति योगीयते श्यामां शैलसमुद्भवां गणरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याघर्मदिनात्ययो हरिकराघातप्रभूतानका
ध्वानो वारिदगर्जितं दिविषितां दृष्टिश्च चञ्चला भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन्मुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आध्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते बीजानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिल योगिभिः सुरगणैर्गेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतिशम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्ष चिन्मूर्तये माया सृष्ट जगत्त्रयाय सकलां नायान्त सञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिशम्भवे नित्यं सोदरपूरणाय सकलानुद्दिश्य वित्ताशय व्यर्थं पर्यटनं करोमि भवत्सेवा न जाने विभो मज्जन्मान्तरपुण्यपाकफलतत्त्वं सर्वः सर्वान्तरः तिष्ठस्येव हितेन पशुपते ते रक्षणीयोऽस्पृहम् एको वारिजबान्धवक्षितिनभो व्याप्तं तमो मण्डलम् विद्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः किन्न भवस्यहो घनतरं कीदृग्भवन्मत्तमा तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं समिच्छति यदा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तदा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाद भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोदस्तेयहृतश्रमेण पदिकश्चायां करोर्वृष्टितो वेतस्वस्थगृहां गृहस्थमतिथीन प्रभुं धार्मिकं दीपं सन्तमसाकुलश्च शिखनं सीतावृतस्थं तदा चेतः सर्वभयापहं व्रजसुखं शम्भो पदाम्भोरुहम् अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुहं सिन्धुस्वरिर्दुर्लभम् प्राप्नोतीह यथा तथा पशुपते पादारविन्दद्वयम् चेतोवृत्तिरूपे च तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपते रङ्गस्य कूचायते गण्डूशाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिं किन्न करोत्यः वनचर भक्तावतंसायते वक्षस्थाडनमन्तकस्य कठिनापस्मारसंवर्धनं भूभृत्पर्यटनं समत्सुरशिरकोटीरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किं वोचितं मच्योतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु वक्षस्थाडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निर्भृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडार्थं सृजपि प्रपञ्चमखिलं क्रीडा मृगास्ते जनाः यत्त्वमाचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य कर्णं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये अमितमृदवृतं मुहूर्तुहन्तीं विमलभवत्पदकोष्ठमावसन्तीं
सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकां जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरण्यनास्मि किं पात्रम् अरहसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं सुलभप्रसन्नमूर्ति अगणितफलदायक प्रभुर्मे जगदधिको हृदिराजशेखरोऽस्ति आरूढभक्तिगुणकुञ्चितभावचापयुक्तैस्तिवस्मरणबाणगणैरमोघैः निर्जिच्चनिर्विशरिपोन्विजयी सुधीन्द्रस्थानन्दमावाहति सुस्थिरराज्यलक्ष्मी ज्ञानाञ्जनेव समवेक्ष तमप्रदेशं भित्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिहते शिवते कृतार्थाः भूतारता मुदमहज्जदपेक्षया श्रीभूतार एव किमतः सुमते लभस्वः केदारमाकरितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदुर्वासनादिभेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतपेटीं वासितां मे तनोतु कल्याणीं सरसुचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढा भक्तिर्महेशपदपुष्करमावसन्ति कादम्बनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाका सज्जन्मनस्समखिलं सफलं च नास्त्यत् बुद्धिस्थिरा भवतु मेश्वरपादपद्मा सक्तावधुर्विरहणीव सदा स्मरन्ति सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विन्ते सदुपचार विधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगी मनस्सो रोजदलसञ्चारक्रमस्त्वत्रमा शम्भो तेन कदं कठोरयमराड्भक्षकवाडक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हामे मनश्चिन्तया चेतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये येऽर्जनिं मनोश्च कठिनं तस्मिन् मठनीतिमा द्राक्षाये गिरिसिंनिकोमलपदन्यासः पुराभ्यासितः नो चेद्दिव्यगृहान्तरेषु सुमनं स्वल्पेषु वेद्यादिषु प्रायः सत्सुशिलातटेषु नटनं शम्भो किमर्थं तव कञ्चित् कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्चनतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैः च नुतिभिः कञ्चित् दशामीदृशीं यः प्राप्नोति मुदा त्वदर्पितमना जीवन् समुक्तः खलु मानत्वं वृषभत्वमद्भवपुषा भार्या त्वमार्यापते गोणित्वं सहिता मृदङ्गवहता चेत्यादिरूपं ददो तत्पादे नयनार्पणं च कृतवान् त्वद्वेह भागो हरिः पूजा पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः जननमृत्युतानां सेवया देवतानां न भवति सुकलेशः संशयो नास्ति तत्रः अजनिममृतरूपं साम्बमीशं भजन्ते यैः परमसौख्यं ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणदुर्यां बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संवत्सत्वं जलधिमदनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लब्धप्रवीणः असनकुसुमभूषा वस्त्रमुख्यां सपर्यां कदय कथमहं ते कल्पयानीन्दुमौले पूजा द्रव्यसमृद्धयो विरचिता पूजां कथं कुर्महे
पक्षित्वं न च वा क्रीडित्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवममा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा हसनं गरलं फणीकलापो वसनं चर्म च वाहनं महोदरः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यदा कृताम्भो निधिसेतुबन्धनः करस्थलाधकृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भव तदा शिवाच्यस्तव भावनक्षमः नतिभिर्नतिभिस्त्वमीश पूजा विधिभिर्ध्यानसमाधिभिर्न तुष्टः धनुषामुसलेन चात्मभिर्वा वदते प्रीतिकरं तदा करोमि वचसा चरितं वदामि शम्भोरहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदाशिवं नमामि आद्या विद्या हृद्गता निर्गतासीद् विद्या हृद्या हृद्गता तत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौले दूरीकृतानि दुरितानि दुरेक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं त्वदीयचरितं निरतं पिबन्तं गौरी समामिह समुद्धर सत्कटाक्षैः सोमकलाधर मौलो कोमलगनकन्दरे महामहसि स्वामिनि गिरिजानाधे मामकहृदयं निरन्तरं रमतं सारसमाते नयने तावेव करौ स एव कृतकृत्यः याये यौ यौ भर्गं वदति क्षेते सदा च तत्स्मरति अतिमृदुलौ मम चरणावति कठिनं ते मनो भवानीश इति विचिकित्सां सन्तज शिवकथमासीद्गिरौ तदा प्रवेशः धैर्याङ्कुशेन निवृतं दृश्य भक्तिशृङ्खलया पुरहरचरणालाने हृदयमदेभं वदावचिन्ते मदवानेश मनः करीकरीयान् परिगृह्य नयेन दग्लिरज्ञा परमस्थाणुपदं दृढं नयामि सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्यां रुद्रभूषा विशेषामुपगतविनयां द्योतमानार्धरेखां कल्याणी देवगौरी प्रिय मम कविता कन्यका त्वं गृहाण इदं ते युक्तं वा परमशिवकारुण्यजलधे गौरोदीर्यरूपं तव पदशिरो दर्शनधिया हरिब्रह्माणौ तौ विभुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि नमसा देवा विरिञ्चादयः शुच्यानां गणनात् प्रसङ्गसमये त्वामग्रगण्यं विदुः महात्म्याग्रविचारणप्रकरणे दानातु शस्तोमव दोता स्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवका स्तोत्रेणालमहं प्रवच्मि मनुषा देवा विराञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः महात्माग्रविचारणप्रकरणे दानातु वस्तोमव दोता स्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवका इति श्री शंकर भगवत्पादकृत शिवानन्दलहरी स्तोत्रं नमः पार्वती पतये हर हर महादेव शंभो शंकर ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय नरो नारायणो भवेत् विष्णुर्वनस्कारो देवदेवो वृषाकविः दामोदरो दीनबन्धो आदिदेवो निरस्तुतः पुण्डरीकवरानन्द परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिबलापः
कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः हरो हर प्रिय स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः धर्मेशो धरणीनाथो देयो धर्ममिताम्बरः सहस्रशीर्षा पुरुषः सहस्राख्यो सहस्रपात् सर्वगः सर्वविस्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षकुलविनाशकः जगत्कर्ता जगज्जर्ता जगज्जेता जनार्दनः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धिकतया वल्लभस्तदा शेषशायी पन्नगारी वाहनो विष्णुरस्रवा माधवो मधुरानादो मुकुन्दो मोहनाशनः दैचारी पुण्डरीकाक्षो अच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नीचा निरामय शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितविभो रुपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीसा सर्वाधारः सनातनः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगिशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति जगदिदं दिव्यं नाम्नामष्टोत्तरशतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसा दुर्गदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुद्राय विचिन्द्र पठेदेकाग्रमानसः तस्य नस्य निर्विपदां राशेरसिद्धिमाप्नुयात् इति श्रीविष्णुस्तोत्रम् హారతే హారతి అందుకోమా లలితమ్మ హారతి అందుకోమా ఆదశక్తివమ్మ లలితమ్మ హారతి అందుకోమా హారతి అందుకోమా లలితమ్మ హారతి అందుకోమా ఆదిశక్తివమ్మ లలితమ్మ హారతి అందుకోమా కదంబవనమందు నవ్వుచు కదిలే మాయమ్మ రత్నాల కాంతులతో రంజిల్లే మా చల్లని తల్లి కదంబవనమందు నవ్వుచు కదిలే మాయమ్మ రత్నాల కాంతులతో రంజిల్లే చల్లని మా తల్లి పంచామృతములతో నిన్ను అభిషేకించెదము పచ్చల హారతులే నీకు సొంపుగా తెచ్చెదము పంచామృతములతో నిన్ను అభిషేకించెదము పచ్చల హారతులే నీకు సొంపుగా తెచ్చెదము చిరగ్నికుండమున హారతి అందుకోమా లలితమ్మ హారతి అందుకోమా ఆదిశక్తివమ్మ లలితమ్మ హారతి అందుకోమా చిరగ్నికుండమున పుట్టిన చిచ్చక్తివి నీవు మల్లెలతో నీకు మాలలు తెచ్చెదము చిరగ్నికుండమున పుట్టిన చిచ్చక్తివి నీవు జాజి మల్లెలతో నీకు మాలలు తెచ్చెదము కుంకుమ పూజలతో మా కోర్కెలు తీర్చెదము ముత్యాల హారతులే నీకు ముదముతో ఇచ్చెదము కుంకుమ పూజలతో మా కోర్కెలు తీర్చెదవు ముత్యాల హారతులే నీకు ముదముతో ఇచ్చెదము హారతి అందుకోమా లలితమ్మ హారతి అందుకోమా ఆదిశక్తివమ్మ లలితమ్మ హారతి అందుకో
అందుకోమా హారతి అందుకో లలితమ్మ హారతి అందుకోమా